गंगाष्टकम् मातशैलसुता सपत्नी वसुधा श्रृंगारहारावली स्वर्गारोहण वैजयंती भवती भागीरथि प्रार्थये त्वत्तीरे वसतस्त्वदम्बुपिबतस्त्वद्वीचिषु प्रेङ्खतस्त्वन्नामस्मरतस्त्वदरपित दृशस्यान्मे शरीरव्ययः त्वत्तीरे तरुकोटरान्तर्गतो गङ्गे विहङ्गो वरं त्वन्नीरे नरकान्तकारिणि वरम् मत्स्योऽथवा कच्छपः नैवान्यत्र मदान्धसिन्धुरघटा सङ्घट्ट घण्टारणत्कारत्रस्त समस्तवैरिवनिता लब्धस्तुतिर्भूपतिः कुक्षापक्षी तुरग उरगः कोऽपि वा वारणो वा वारीणस्याञ्जननमरणक्लेशदुःखा सहिष्णुः न त्वन्यत्र प्रविरलरणत्कङ्कणक्वाणमिश्रम् वारस्त्रीभिश्च मरमरुता वीजितो भूमिपालः काकैर्निष्कुषितमुष्वभिः कवलितम् गोमायुभिरलुण्ठितम् स्रोतोभिश्चलितम् तटाम्बुलुलितम् वीचीभिरान्दोलितम् दिव्यस्त्रीकरचारुचामरमरुत्संवीज्यमानः कदा द्रक्षेऽहम् परमेश्वरि त्रिपथगे भागीरथिस्वं वपुः अभिनवबिसवल्ली पादपदमस्य विष्णोर्मदनमथनमौलेर्मालती पुष्पमाला जयति जयपताका काप्यसौमोक्षलक्ष्म्याः क्षपितकलिकलङ्का जाह्नवी नः पुनातु जयति जयपताका काप्यसौमोक्षलक्ष्म्याः क्षपितकलिकलङ्का जाह्नवी नः पुनातु एतत्तालतमालसालसरलव्यालोल वल्लीलताच्छन्नं सूर्यकरप्रतापरहितं शङ्खेन्दुकुन्दोज्ज्वलम् गन्धर्वामरसिद्धकिन्नरवधूत्तुङ्गस्तनास्फालितम् स्नानाय प्रतिवासरं भवतु मे गाङ्गञ्जलम् निर्मलम् गाङ्गं वारि मनोहारी मुरारिचरणच्युतम् त्रिपुरारिशिरश्चारि पापापहारि पुनातु माम् पापापहारि दुरितारि तरङ्गधारि शैलप्रचारि गिरिराज गुहाविदारि झङ्कारकारि हरिपाद रजोपहारि गाङ्गं पुनातु सततं शुभकारि वारि गङ्गाष्टकं पठति यः प्रयतः प्रभाते वाल्मीकिना विरचितं शुभदं मनुष्यः प्रक्षाल्य गात्रकलिकलमश पङ्कमाशु मोक्षं लभेत् पतति नैव
नरो भवाब्धौ। इति श्री महर्षि वाल्मीकि विरचितं गंगाष्टकं सम्पूर्णं। श्री गंगारपणमस्तु। गंगा माता की जय।